नमस्ते प्रिय प्रेक्षकाः। अथ श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानविज्ञानयोगमिति सप्तमतम अध्यायः समुद्धृतः षोडशतमश्लोकः अहमत्र पठामि। चतुर्विधा भजन्ते मां जना सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। अतः श्लोकस्य पदच्छेदः चतुर्विधाः भजन्ते मां जनाः सुहृदिनः अर्जुन अर्थः जिज्ञासुः अर्थार्थी ज्ञानी च भरतर्षभ। अनन्तरम् अन्वयः भो भरतर्षभ अर्जुन अर्थः जिज्ञासुः अर्थार्थी ज्ञानी च चतुर्विधाः सुहृदिनः जनाः मां भजन्ते। अन्ते सारांशश्च भगवान् कृष्णः अर्जुनम् इत्थम् उपदिशति। भो भरतर्षभ अर्जुन दुःखितः परमार्थतत्त्वाभिलाषी धनादिकाम्यवस्तूनाम् इच्छुः आत्मज्ञानी च चतुर्विधाः पुण्यात्मानः मामेव भजन्ते। एषः एव अस्य श्लोकस्य सारांशः आशयः। धन्यवादः।